ॐ नमो भगवते वासुदेवाय नमः। ॐ नमो भगवते वासुदेवाय नमः। ॐ विश्वं विष्णुवषट्कारो भूतभव्य भवत प्रभु। भूतकृत भूतभृत भावो भूतात्मा भूतभावनः। भूतात्मा परमात्मा च मुक्तानां परमं गति। अव्यय पुरुष साक्षी क्षेत्रज्ञो अक्षर एव च। योगो योगविदां नेता प्रधान पुरुषेश्वरः। नारसिंह वपुः श्रीमान् केशव पुरुषोत्तमः। सर्व शर्व शिवस्थाणुभूतादिनिधि अव्ययः। संभवो भावनो भर्ता प्रभव प्रभु ईश्वरः। स्वयंभू शम्भुवादित्य पुष्कराक्षो महास्वनः। अनादिनिधनो धाता विधाता धातुरुत्तमः। अप्रमेयो ऋषिकेश पद्मनाभो अमरप्रभुः। विश्वकर्मा मनुस्त्वष्टास्थविष्ठस्थविरो ध्रुवः। अग्राह्य शाश्वतः कृष्णो लोहिताक्षः प्रतरदनः। प्रभूतः त्रिककुबधाम पवित्रं मङ्गलं परम्। ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः। हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः। ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः। अनुत्तमो दुराधर्षः कृतज्ञः कृति आत्मवान्। सुरेशः शरणं शरमविश्वरेताः प्रजाभवः। अहसंवत्सरो व्यालः प्रत्ययः सर्वदर्शनः। अज सर्वेश्वर सिद्धः सिद्धि सर्वादि अच्युतः। वृषाकपियमेयात्मा सर्वयोगविनिःसृतः। वसु वसुमनाः सत्यः समात्मा संमितः समः। अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। रुद्रो बहुशिरा बभ्रुविश्वयोनिः शुचिश्रवाः। अमृतः शाश्वतः स्थाणु वरारोहो महातपाः। सर्वगः सर्वविद्भानुविश्वक्सेनो जनार्दनः। वेदो वेदविद् अयङ्गो वेदाङ्गो वेदवित्कविः। लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः। चतुरात्मा चतुर्व्यूह चतुर्दंष्ट्र चतुर्भुजः। वरोभोरुदमो धौमः सत्तः सत्यदराकनः। निमिषो अनिमेष सत्वी वाचस्पतियोदारधिः। अप्रमीग्रमनीषीणान् न्यायोऽनेकासमेरनः। सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात्। प्रवर्कनो निवृत्तात्मा संवृतः संप्रवर्दनः। अहसंवर्तको वह्मियमिरो दृढमीधरः।
सत्कर्ता सिफृत साधज हम नारायणो नरः ऋसंख्येयो अप्रमेयात्मो विशिष्ट शिष्टकृत् शुचिः सिद्धार्थ सिद्ध संकल्प सिद्धगः सिद्ध साधनः ऋषाहे विशुद्धो विष्णु वशे परमा वृषोदरः बर्खनो बरथमामिश्च विदितः श्रुतिसागरः सुभुजो दुर्धरो वाग्मिमहेन्द्रो वसुदो वसुर् नैकरूपो बृहदरूपः शिपिविष्ट प्रकाशनः ओजतेजो द्युतिधर प्रकाश आत्मा प्रतापनः रुद्धस्पष्टाक्षरो मन्त्रचन्द्रांशु भास्कर द्युतिः अमृतांशूद्भवो भानुः शशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवत्नाथः पवनः पावनो अनलः कामः कामकृतकान्तः कामप्रदः प्रभुः युगादिकृतयुगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजित् अनन्तजित् इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृष क्रोधः क्रोधकृतकर्ता विश्वबाहु महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुज अपामनिधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानु आदिदेवः पुरन्दरः अशोकतारणतारः शूरः शौरी जनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभो अरविन्दाक्षः पद्मगर्भः शरीरभृतः महर्धिदद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवानसमितिञ्जयः विक्षरो रोहितो मार्गो हेतुदामोदरः सहः महीधरो महाभागो वेगवानमिताशनः उद्भवः शोभनो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः परररद्विपरमस्पष्टः तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो अनयः वीरः शक्तिमतां श्रेष्ठधर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुर्धोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थो अनर्थो महाकोशो महाभोगो महाधनः
अनिर्विन्नः स्थविष्ठो अभुर्धर्मयूपो महामखः नक्षत्रनेमि नक्षत्री क्षमः क्षामः समीहनः यज्ञयुज्यो महेज्यश्च क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् शूररतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुरतः मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्ववशो व्यापी नैकात्मा नैककर्मकृतः वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुबः धर्मकृतः धर्मी सदसत्क्षरम् अक्षरम् अदिज्ञाता सहस्रांशु विधाता कृतलक्षणः गभस्तिनेमिः सत्त्वस्थसिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेषु देवपदपरः तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपो अमृतप सोमः पुरुजित पुरुषोत्तमः विनयो जयः सत्यसन्धो दाशारः सात्वतां पति जीवो विनयित साक्षी मुकुकुन्दो अमित विक्रमः अम्भो निधिरनन्तात्मा महोदधिशयो अन्तकः अजो महारस्वाभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्द सत्यधर्मा त्रिविक्रम महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्ग कृतान्तकृत महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्ग कृतान्तकृत महावराहो गोविन्द सुषेण कनकाङ्गदी गुह्यो गम्भीरो गहनो गुप्तश्चक्रदाधरः वेदास्वाङ्गोजित कृष्णो दृढः संकर्षणो अच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णु गतिसत्तमः सुधन्वखण्ड परशुर्दारुणो द्रविणप्रद दिवि स्पृक् सर्वदृक् व्यासो वाचस्पति अयो निजः शुभाङ्गः शान्तिदः स्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता विषभाक्षो विषप्रियः अनिवर्ती निवर्तात्मा संक्षेप्ताक्षेमकृच्छ्रियः श्रीदत्सवक्षा श्रीवास श्रीपति श्रीमितवावरः श्रीधर श्रीश श्रीनिवास श्रीनिधि श्रीविभावन श्रीधर श्रीकर श्रेय श्रीमान् लोकत्रयाश्रय सक्षसौङ्गः शतानन्दो नन्दिर्ज्योतिर्गणेश्वर विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्न संशयः उदीर्ण सर्वतः चक्षुरनीश शाश्वत स्थिरः भूषयो भूषण भूतिर्विशोकः शोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नोमित विक्रमः कालनेमिनिहावीर शौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशिव केशिहा हरिः
कामदेरः कामपालः कामीकान्तः कृतागमः अनिर्देश्यवपुर्विष्णौ वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्मदिवर्धनः ब्रह्मदि ब्रह्मणो ब्रह्मी ब्रह्मज्ञो ब्रह्मणप्रियः सक्षः सौङ्गः शतानन्दो नन्दिर्ज्योतिर्गणेश्वर विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्न संशयः उदीर्णः सर्वतः चक्षुर्निशः शाश्वतस्थिरः भूषयो भूषणभूतिर्विशोकः शोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरतः प्रद्युम्नो मामिक्रमः कालनेमिनिहावीरः शौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरे कामदेवः कामपालः कामीकान्तः कृतागमः अनिर्देश्यः पुरविष्णु वीरो अनन्तो धनञ्जयः प्रप्रम्यो ब्रह्मकृत् ब्रह्म ब्रह्मणः ब्रह्मविद् ब्रह्मणो ब्रह्मी ब्रह्मज्ञो ब्रह्मणप्रियः सोऽन्नो वरनो हीनान्गो मनाक्षिसङ्गराङ्गदि हीनो हाविशाशून्यो कृपाशीलचरश्चरपदि आमानि मानगो मान्यो रोकस्कूमे जिहोगदिक् सोडेधो मेघजोधन्यः सद्यमी भागरावीरः बीजो विशोचचिधरः सरदिशस्थितबहमरः यत्रहो मित्रहो व्यक्रोमितशृङ्गो वदाकजः चतुर्होर्ति चतुरो बाहुश्चतुर्ण्यो चतुर्नदिः चतुरर्वा चतुर्भावि चतुर्नेणवदेकपरा समामर्तो वनपक्कापभुर्जयौ पुरजिक्का भुर्यभो दुर्गमो दुर्गो दुरासुतुरहरिः शोभाङ्गो लोकसारङ्गः सुदङ्कुस्तङ्कवर्धनः इन्द्रकणं भारभृत्कथितो योगी योगीश सर्वकामदः आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यसत्यधर्मपरायणः अभिप्रायः प्रियार्हो वरः प्रियकृतप्रीतिवर्धनः विहाय सगतिर्ज्योतिः सुरुचिरुतभुगविभुः रविर्विरोचन सूर्यसविता रविलोलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णः सदा महर्षिलोकधिष्ठानमद्भुतः सनातनतमः कपिलः कपिर्व्ययः स्वस्तिदः स्वस्तिकृतः स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिण अरौत्र कुण्डली चक्री
विक्रम्यूर्जितशासनः शब्दातिगः शब्दसः शिशिरः शर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः शमिनाम्बरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरहारक्षणः सन्तो जीवनपर्यवस्थितः अनन्तरूपो अनन्तश्री जितमन्युभयापः चतुरश्रो गम्भीरात्मा विदिशो व्यादिशो दिश अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादि भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः प्रमाणं प्राणनिलयः प्राणभत प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहन यज्ञभृत्यज्ञगट्यग्री यज्ञभुक्यज्ञसाधनः यज्ञान्तकृतयज्ञगुह्यमन्नमन्नादेव च आत्मयोनि स्वयं जातो वैखानः सामगायन देवकीनन्दनः सृष्टाक्षितीश पापनाशन शङ्खभुङ्नन्दकी चक्री शार्ङ्गधन्वा गदाधरः रथाङ्गपाणिरुक्षोभ्य सर्वप्रहरणायुध सर्वप्रहरणायुध ॐ नमःति वनमालिगदी शार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णु वासुदेवो अभिरक्षतु।